वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा वागर्ताविव संवृत्तौ वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ येनाक्षरसमां न्यायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं पररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदये। अस्तु, अद्य एतत् स्लैड् दृश्यते वा? आम् दृश्यते। अलङ्कारः अस्तु, वयम् इतः पर्यन्तं अलङ्काराणां विषये किं किं पठितवन्तः इति एकवारं पश्यामः। तत्पूर्वं एकं प्रार्थना अस्ति, एका प्रार्थना अस्ति। तत्र मालती कक्ष्यायां ग्रेडर्स् गृहपाठस्य किञ्चित् साहाय्यम् आवश्यकमस्ति। भवन्तः कोऽपि तत्र कार्यं कर्तुं शक्यन्ते चेत् लाभाय भवति। कृपया चिन्तयन्तु कः अथवा का कर्तुं शक्यते इति। यः कोऽपि कर्तुम् इच्छति अनुराधा महोदयायाः सम्पर्कं कुर्वन्तु इति प्रार्थये। अस्तु, अलङ्काराः। तत्र शब्दालङ्कारः अर्थालङ्कारः इति अलङ्कारद्वयं वयं पठितवन्तः। तत्र शब्दालङ्कारे अनुप्रासः यमकः इति पठितवन्तः। अनुप्रासः तत्रापि छेकानुप्रासः वृत्त्यनुप्रासः इति आसीत्। तदनन्तरम् अर्थालङ्कारे किं किं पठितवन्तः? उपमा, रूपकम्, अतिशयोक्तिः। अत्र उपमा इत्युक्ते तस्य लक्षणं किम्? उपमायाः लक्षणं किम्? चत्वारि अङ्गानि सन्ति। उपमानम्, उपमेयम्, उपमेयम्, उपमानं, सादृश्यं। सादृश्यम्। ओके। उपमान उपमेययोः सादृश्यम्। तत्र एषा मम गृहस्य लक्ष्मीः इव इति वदामश्चेत् तत्र उपमानङ्कारः। रूपकं तत्र अभेदम्। उपमान उपमानयोः, उपमेय उपमानयोः अभेदः। अभेदः, सम्यक्। तत्र किं भवति? उपमान उपमेययोः भेदः न भवति। एषा साक्षात् लक्ष्मीः। तदनन्तरम् अतिशयोक्तिः। तत्र किं भवति? उपमानेन एव वर्णनं। तत्र किं भवति? उपमेयं विना उपमानरूपेण एव वर्णनं भवति। लक्ष्मीः मद्गृहे वसति। अस्तु,
अद्य वयं किं कुर्मः इत्युक्ते अग्रिम अलङ्कारं पश्यामः। अर्थान्तरन्यासः इति एकम् अलङ्कारम् अस्ति। तत्र अलङ्कारस्य अर्थान्तरन्यासालङ्कारस्य लक्षणं किम् इत्युक्ते उक्तिरर्थान्तरन्यासः स्यात् सामान्यविशेषयोः। इत्युक्ते न्यासस्य किं भवति, तत्र कश्चित् सामान्यनीतिः उच्यते। तदनन्तरं तस्य विशेष उदाहरणं च दीयते, अथवा उदाहरणं दत्वा तदनन्तरं सामान्यनीतिः किम् इति तत्र उच्यन्ते। उदाहरणार्थं हनुमान् अब्धिम् अतरत् दुष्करं किं महात्मनाम् इत्यस्ति। अत्र हनुमान् अब्धिः इत्युक्ते सागर समुद्रम् अतरत्। हनुमान् समुद्रम् अतरत्, सागरं तीर्णवान्। दुष्करं किं महात्मानां कृते किमपि कार्यं दुष्करं कष्टकरं क्लिष्टतरम् इति न भवति। महात्मानः किमपि कार्यं भवतु धैर्येण कार्यस्य कथं समापनीयम् इति चिन्तयन्ति, तस्य कार्यं समापयन्ति च। अत्र उदाहरणं किमस्ति? हनुमान् अब्धिम् अतरत्। सामान्यनियमः, सामान्यनीतिः इत्युक्ते जनरल स्टेटमेंट। तत्र दुष्करं किं महात्मनाम् एव। अग्रे भ्रष्टः सः आरक्षकैः गृहीतः, लवणं पीतवान् जलं पिबेत् एव। अत्र कोऽपि वक्तुम् इच्छति वा? सामान्यनीतिः का इति उदाहरणं किम्? सामान्यनीतिः लवणं पीतवान् जलं पिबेदेव। लवणं पीतवान् जलं पिबेदेव। अस्माकं गृहे अपि सर्वदा वदन्ति किल, तत्र यदा कोऽपि किञ्चित् अस्माकं कृते किञ्चित् कष्टं ददाति, अस्मान् पीडयति, तदा गृहे सर्वे किं वदन्ति? अहो मा चिन्तयतु, लवणं पीतवान् जलं पिबेदेव। यदि सः अथवा सा इदानीं कष्टं ददाति भवतः कृते, भवत्याः कृते पीडां ददाति चेत् तस्य कर्मफलं सः एव अनुभवति, सः अथवा सा कस्यापि। अतः लवणं पीतवान् जलं पिबेदेव। इदानीं लवणं स्वीकुर्मः चेत् किं भवति? अधिकदाहः जायते, तदा जलं पुनः अधिकं जलं पिबामः। तथा अत्र उदाहरणं किमस्ति? भ्रष्टः सः आरक्षकैः गृहीतः। सः भ्रष्टाचारं करोति कोऽपि, तदा किं भवति? आरक्षकाः तं गृहीत्वा कारागृहं नयन्ति। अतः अत्र आरक्षकैः गृहीतः तत् वाक्यम् उदाहरणम् अस्ति। अग्रे दैवानुकूले सति
किं न सिद्ध्यति पश्य सः निर्धनः निधिप्राप्त्या धनिकः अभूत्। अत्र निर्धनः निधि प्राप्य हा सामान्य नीतिः। अत्र किं भवति, यस्यापि लक् इति वदामः किल, इत्युक्ते अस्माकं सर्वम् अनुकूलकरम् अस्ति चेत्, दैवानुकूलः अस्ति चेत् तदा किं भवति, किमपि कार्यं भवतु सरलतया वयं तस्य कार्यं कर्तुं शक्नुमः। अत्र निर्धनः आसीत् पूर्वं सः, तस्य दैववशात् निधिः प्राप्यते तेन, तदा सः तत्क्षणमेव धनिकः भवति। अतः दैवानुकूले सति किं न सिद्ध्यति इति सामान्यनीतिः। पश्य सः निर्धनः निधिप्राप्त्या धनिकः अभूत् इति उदाहरणम्। भगिनी, कन्नड भाषायां वयसदे बन्ध भाग्य इति उक्तं न? आम्, तदेव तथा एव अत्र आङ्ग्ल तेलुगु भाषायामपि एवमेव अस्ति। इदानीम् अहं विस्मरामि। अस्तु, अग्रे पश्यामः। In English they say, when God be with you, who can be against you? हिंदी भाषायामपि अस्ति किल, छप्पर फाड़ के, something like that. When God देता है तो छप्पर फाड़ के देता है, छप्पर फाड़ के देता है। Actually, this is called a rhetoric question in English, isn't it? Daivanukule sati kim na siddhyate. It's called a rhetoric question in English grammar. इदानीं काव्येभ्यः अर्थान्तरन्यासः कथं भवति इति पश्यामः। तत्र एतदस्ति, एकं सुभाषितम् इति वक्तुं शक्यते। तत्र किम् इत्युक्ते, गुणवद् वस्तुसंसर्गात् याति स्वल्पोऽपि गौरवम्, पुष्पमालानुषङ्गेण सूत्रं शिरसि धार्यते। तत्र किं भवति इत्युक्ते, पुष्पमालानुषङ्गेण, पुष्पमाला अस्ति, तस्य संपर्केण किं भवति, सूत्रमपि शिरसि धार्यते। केवलं सूत्रं स्वीकृत्य वयं शिरसि तस्य धारणं न कुर्मः, किन्तु पुष्पमालायाः सहवासेन सूत्रस्यापि गौरवं प्राप्यते, सूत्रमपि गौरवं प्राप्यते। तथा गुणवद् वस्तु संसर्गात् इत्युक्ते यत् वस्तु भवतु अथवा कोऽपि उत्तमपुरुषः गुणवान् भवतु, तस्य संसर्गेण, तस्य संपर्केण किं भवति, अल्पः अपि गौरवं प्राप्नोति। अत्र सामान्यनीतिः गुणवत् संसर्गात् याति स्वल्पोऽपि गौरवम्। उदाहरणमस्ति, पुष्पमालानुषङ्गेण सूत्रं शिरसि धार्यते। तमिळ् मध्ये अपि अस्ति, पूवोड சேர்ந்த நாரும் மணம் பெறும்। तदेव, सम्यक्। अग्रे उद्यमेन, एतत् सर्वे जानन्ति किल, उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः।
अत्र किं वदति? उद्यमस्य सिद्ध्यन्ति प्रयत्नेनैव वयं साधयितुं शक्नुमः किमपि कार्यं, केवलम् आशया न। तदेव इत्युक्ते तत्र चिन्तनं योग्यः नास्ति। तदेव वयं केवलम् एवं चिन्तयामः, अहो अहं कार्यं एतत् कार्यं समापयामि इति चिन्तनं कृत्वा तस्य कृते कार्यस्य कृते उद्यमं प्रयत्नं कार्यं न कुर्मः चेत् तदा तत्र कार्यस्य सफलता न भवति। केवलं चिन्तनेन कार्यं न भवति, तत्र परिश्रमः आवश्यकः। न हि सुप्तस्य सिंहस्य, सिंहः बहु पराक्रमी, तथापि सः गत्वा अन्वेषणं कृत्वा मृगान् मारयति चेत् तदा एव तस्य आहारः लभ्यते। यदि सिंहः केवलं निद्रां कृत्वा अस्तु मृगः आगच्छतु मम मुखे इति चिन्तयति चेत् तादृशचिन्तनेन कार्यं न भवति, तस्य बुभुक्षा न बुभुक्षायाः निवारणं न भवति। अतः कार्यसाफल्यार्थम् उद्यमः परिश्रमः आवश्यकः। अत्र सामान्यनीतिः इत्युक्ते उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। अवगतं वा? अग्रे ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूजा व्यतिक्रमः। अत्र पूजा व्यतिक्रमः इति भवतु, तत्र टङ्कणदोषः अस्ति। पूजा व्यतिक्रमः। अस्तु, अत्र किम् इत्युक्ते एतत्तु रघुवंशस्य श्लोकमस्ति। अत्र किम् अभवत् इत्युक्ते दिलीपः सः सुदक्षिणा, तस्याः पत्नी सुदक्षिणा, तयोः पुत्रभाग्यं नासीत्। तदा तौ वसिष्ठस्य आश्रमं गत्वा, तेषां कुलगुरुः वसिष्ठः आसीत् किल, तत्र गत्वा महर्षिणा पृष्टवन्तः किमर्थम् अस्माकं पुत्रभाग्यं नास्ति इति। तदा वसिष्ठः ध्यानं कृत्वा तपोबलेन कथयति, पूर्वं कदाचित् दिलीपः तत्र इन्द्रलोकं गत्वा इन्द्रस्य साहाय्यार्थं पुनरागमनसमये मार्गे कामधेनुः आसीत्। किन्तु तत्र दिलीपः किं कृतवान्, तस्य पूजां न कृतवान् तस्याः। तदा तां दृष्टवान् अपि न, सः वेगेन गच्छति, तत्समये अनवधानेन सः न दृष्टवान् कामधेनु। तस्य प्रभावः किम् अभवत् इत्युक्ते तस्य औदासीनस्य कारणेन दिलीपस्य
सन्ततिः नास्ति इति वसिष्ठेन ज्ञातम्। तदा वसिष्ठः वदति आत्मनः ईप्सितम् इत्युक्ते तव पुत्रप्राप्तेः इच्छा यदस्ति आत्मनः ईप्सितं तत् अवज्ञानात् इत्युक्ते कामधेनोः अवमाननात् अथवा तिरस्कारात् सार्गलं विद्धि। अर्गलम् इत्युक्ते विघ्नः, सार्गलम् इत्युक्ते विघ्नसहितम् इति जानातु। किम् इत्युक्ते पूजा व्यतिक्रमः इत्युक्ते पूज्याः इत्युक्ते गौरव येषां कृते गौरवं दातव्यं, येषां पूजां करणीयं गुरुवर्यः इत्युक्ते गुरवः, तदनन्तरं अस्माकं एतत् गोमाता तु अस्माकं बहु पूजनीया किल। तादृश समये श्रेष्ठानां पूजायां व्यतिक्रमः भवति चेत्, व्यतिक्रमः इत्युक्ते तत्र तिरस्कारः इति स्वीकर्तव्यम्। तस्य प्रभावः किं भवति इत्युक्ते सर्वेषां श्रेयः प्रतिबध्नाति इत्युक्ते उत्तमकार्येषु विघ्नाः भवन्ति। अत्र पुत्रप्राप्त सन्ततिः न भवति इति न उक्तवान् महर्षिः, सः उक्तवान् तत्र विघ्नः अस्ति, केवलं विघ्नः अस्ति। अतः किं करणीयम् इति अग्रे सः वदति, दिलीपः तत्सर्वं पालयति। अतः अत्र सामान्यनीतिः किमस्ति, ईप्सितं तदवज्ञानात् विद्धि सार्गलम् आत्मनः, प्रतिबध्नातिः तत्र पूज्य पूजा व्यतिक्रमः इति नीतेः उदाहरणम्। अवगतं वा? आं महोदय। अग्रे पश्यामः। एतदपि कालिदासस्य अभिज्ञानशाकुन्तलस्य श्लोकमस्ति। तत्र किं भवति इत्युक्ते प्रथमवारं दुष्यन्तः तां शकुन्तलां पश्यति। तत्समये सः एतत् श्लोकं वदति, सरसिजम् अनुविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशोः लक्ष्मीं तनोति। इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी किमिव हि मधुराणां मण्डनं नाकृतीनाम्। तत्र सरसिजम् इत्युक्ते कमलं। कमलं शैवलेन अनुविद्धम् अपि रम्यम्। शैवलम् इत्युक्ते तत्र पङ्कः इति न, आल्गे इति वदामः किल, तादृश सस्य सम्पत् इति वक्तुं शक्यते। तत्र सरसिजं शैवलेन अनुविद्धमपि रम्यमेव मनोहरमेव दृश्यते। कमलं शैवलैः परिवृतं चेदपि मनोहरं सुन्दरं दृश्यते। एवमेव what is the meaning? Algae fungi, green fungus type on the water.
in water. That sentence, what does it mean? Sarasijam anuviddham shailan. Shaivalena anuviddham ityukte shaivalaihi, it is surrounded by the shaivalam. Okay. Though it is surrounded by the shaivalam, Sarasijam ityukte kamalam, ramyam. Still, yeah. Ramyam manoharam drishyate. Tadanantaram malinamapi himamshoh lakshmim tanoti. Tatra himamshuh ityukte chandraha. Chandraha kalankayuktah. Tatra vayam drashtum shaknumah kila. Tatra kala ityukte kalankah drishyate eva chandre. Kintu मलिनयुक्तः चन्द्रः अपि लक्ष्मीं तनोति, सन्तोषं ददाति, आह्लादं जनयति. लक्ष्म इत्युक्ते कलङ्कम्. लक्ष्मीं तनोति इत्युक्ते आह्लादं जनयति इति, सन्तोषं ददाति, एतत् सर्वम्. तत्र इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी. इयं तन्वी, तन्वी इत्युक्ते एषा सुन्दरी. वल्कलेन अपि अधिकमनोज्ञा दृश्यते. किमिव हि मधुराणां मण्डनं नाकृतीनां. तत्र मधुराणां तत्र किं भवति इत्युक्ते मधुराणाम् आकृतीनाम् इत्युक्ते नेचुरली ब्यूटिफुल इति वदामः किल. सः प्रकृतिसहज सौन्दर्यं यदस्ति, आकृतिः इत्युक्ते फार्म्स्, वस्तु भवतु अथवा पक्षी भवतु, मनुष्याः भवन्तु, किमपि आकृतिः. मधुराणाम् आकृतीनां किमिव मण्डनं न हि. या आकृतिः स्वभावतः मधुरा भवति. अत्र मधुरा इत्युक्ते सामान्यतः वयं किं चिन्तयामः? शर्करा अथवा स्वीट्, खाद्यपदार्थः. किन्तु अत्र मधुरा इत्युक्ते प्रकृतिसहज सौन्दर्यं यदस्ति तत्. या आकृतिः स्वभावतः मधुरा भवति तस्याः किम् अलङ्काराः न भवति इत्युक्ते तादृश आकृतिः यत् किमपि धरति तत् सर्वम् अलङ्कारः एव. नेचुरली सहज सौन्दर्यम् अस्ति तत्र. अतः तत्र किमपि धरति आवश्यकमेव न इति. अस्तु, अत्र उदाहरणत्रयम् अस्ति. सरसिजमनुविद्धं शैवलेनापि रम्यम् इति. तदनन्तरं मलिनमपि हिमांशोः लक्ष्मीं तनोति. इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी. एतत् सर्वम् उदाहरणम् अस्ति. उदाहरणानि. मनोज्ञा इत्युक्ते अधिक मनसि सौन्दर्य संतोषं जनयति. इसमें it comes in मनोज्ञा त्रिभुवनभूतिकरी प्रसीद मह्यम. I think Kanakadarastavam or some Lakshmi, this thing it comes. मनोज्ञा त्रिभुवनभूतिकरी प्रसीद मह्यम दासी भूतस्ति. लक्ष्मी. महोदय एकवारं पुनः वदतु मीनिंग अर्थं. मनसि आह्लादं जनयति. ज्ञा इत्युक्ते ज्ञानमेव.
ज्ञा अवबोधने इति धातुः। तत्र ज्ञानम् इत्युक्ते अधिक सन्तोषम् इति अत्र स्वीकुर्मः। एषा किमर्थम् इत्युक्ते अत्र तन्वी तस्याः विषये उक्तमस्ति, अतः अधिकमनोज्ञां ददाति इति। वल्कलेन वल्कलं सा केवलं वल्कलमेव धृतवती। वल्कलम् इत्युक्ते किम्? डियर् स्किन् न, डियर् स्किन् नास्ति, तत्र वृक्षस्य अतः केवलं वल्कलं धृत्वा अपि तस्याः अधिकसौन्दर्यं जायते। अतः किमिव हि मधुराणां मण्डनं नाकृतीनाम्। अवगतं वा? अग्रे श्लेषालङ्कारः। तत्र किम् इत्युक्ते श्लेषालङ्कारः बहु सर्वेषु अलङ्कारेषु श्लेषालङ्कारः बहु तस्य सौन्दर्यमपि इतोपि अधिकः इति वक्तुं शक्यते। तत्र नानार्थसंश्रयः श्लेषः। श्लेषालङ्कारे किं भवति इत्युक्ते भिन्नार्थाः एकस्मिन्नेव वाक्ये भिन्नार्थाः भवन्ति। तत्र एकेन वाक्येन अनेकाः अर्थाः भवन्ति अथवा अर्थद्वयमपि भवति इति वक्तुं शक्यते। अत्र कादम्बरी रसज्ञानाम् आहारोऽपि न रोचते इत्यस्ति। अत्र कादम्बरी इत्युक्ते बाणभट्टस्य प्रसिद्धं गद्यकाव्यमस्ति। कादम्बरी रसज्ञानां तस्य कादम्बर्याः पठनेन किं भवति? तद् रसस्य कादम्बर्याः रसास्वादनेन आहारः अपि न रोचते। अद्भुतं काव्यमस्ति तत्। तत् पठित्वा किं भवति? अस्माकं किञ्चिदपि अन्यत् कार्यं करणीयम् इत्यपि न अन्यकार्ये रुचिः न भवति। तादृश काव्यमस्ति तत्। अस्य अन्यदेकः अर्थः कुर्मः चेत् कादम्बरी इति मद्यं। मद्यपानेन किं भवति? मद्यपानेन अपि आहारः न रोचते किल? मद्यपानं यः मद्यपानं करोति, इदानीन्तनकाले अधिकाः जनाः मद्यपानं कुर्वन्ति किल? तेषां कृते अपि आहारः न रोचते इति अर्थद्वयं कर्तुं शक्यते अत्र। अग्रे माघे मेघे गतं वयः। माघः इत्युक्ते माघमासः। माघमासः, the poet also. माघमासः तत्र चैत्रः वैशाखः इत्यस्ति किल? तत्र माघमासे तस्मिन् मासे किं भवति इत्युक्ते तत्र मेघः जलदः क्लौड् मेघः मेघे आकाशे, अत्र आकाशे इति स्वीकर्तव्यं। वयः इत्युक्ते पक्षी। माघमासे आकाशे पक्षी गतः।
अन्यदर्थं किं वदामः इत्युक्ते माघः इति शिशुपाल वधस्य कविः रचनाकारः सः शिशुपालवधम् अद्भुतरीत्या लिखितवान् तदनन्तरं मेघदूतम् इति कालिदासस्य कृतिः खण्डकाव्यम् अस्ति तत्र वयः इत्युक्ते आयुः अस्माकं जीवनं माघस्य शिशुपालवधं पठित्वा कालिदासस्य मेघदूतं पठित्वा एव गतः किञ्चित् म्यूट् करणीयम् अधिक ध्वनिः आगच्छति सर्वे म्यूट् कुर्वन्तु अतः अत्र अर्थद्वयम् अवगतं वा माघः शिशुपालस्य ओके वयः इत्युक्ते एज् आयुः that means one lifetime is not enough to read all this तदेव एतत्तु सागरः इव संस्कृताभ्यासः सागरः इव इदमपि उक्तं न माघे सन्ति त्रयः गुणाः बाणभट्टेरिदं त्रयम् उपमा कालिदासस्य भारवेः अर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयः गुणाः अथवा बाणभट्टेरिदं त्रयम् तत्र बाणभट्टेरिदं त्रयम् इति न वदन्ति बाणस्य कृते अन्यदेकम् अस्ति बाणोच्छिष्टं जगत् सर्वम् इत्युक्ते सः सर्वान् विषयान् जानाति तस्य जीवितकथा एव बहु रोमाञ्चकरी अस्ति तद् अग्रे पठामः इदानीम् अत्र माघे मेघे वयः इति पदत्रये अपि श्लेषः दृश्यते अर्थद्वयं दृश्यते अस्तु अग्रे राजा मृदुलैः करैः जनानां हृदयं हरति अत्र राजा इत्युक्ते नृपः नृपः मृदुलैः करैः इत्युक्ते भागधेयः इति वदामः टैक्सेस् मृदुलैः करैः इत्युक्ते सा तत्र अधिक भागधेयं न स्वीकरोति राजा किञ्चिदेव स्वीकरोति तदा किं भवति जनानां हृदयं हरति सः जनप्रियः भवति इत्युक्ते लेस् टैक्सेस् तेन कारणेन जनाः तं बहु तस्य विषये प्रीतिं दर्शयन्ति इति अन्यदेकः अर्थः इत्युक्ते राजा इत्युक्ते चन्द्रः चन्द्रः इत्यपि एकः अर्थः चन्द्रचूडः इति वदामश्चेत् ईश्वरः अतः राजमौलिः चन्द्रचूडः तत्तु चन्द्रस्य आगच्छति राजमौलिः इति वदामः चेत् तदा चन्द्रं शिरसि धरति तदा किं भवति चन्द्रः मृदुलैः करैः इत्युक्ते किरणाः चन्द्रकिरणाः किरणैः जनानां हृदयं हरति चन्द्रकिरणैः किं भवति कवयः काव्यं लिखन्ति जनाः सन्तोषम् अनुभवन्ति सर्वेषां
मनसि आनन्दः जायते चन्द्रं दृष्ट्वा। अतः राजा चन्द्रः मृदुलैः करैः जनानां हृदयं हरति। अग्रे वृद्धिः को वा न वाञ्छति। तत्र वृद्धिः इत्युक्ते अभिवृद्धिः। अस्माकं जीवने वयं प्रोग्रेस् इति वदामः किल, अभिवृद्धिं प्राप्नुमः चेत् सन्तोषकरं। तदनन्तरं वार्धुष्यं, इण्टरेस्ट् आन् लोन्, तदपि एकः अर्थः। अग्रे श्लेषालङ्कारः कीदृशः इत्युक्ते श्लेषालङ्कारः द्विविधः भवति। तत्र बहुविधाः सन्ति। इदानीम् अत्र द्विविधः, अभङ्गश्लेषः सभङ्गश्लेषः इति। अभङ्गः तत्र तस्य ब्रेक् न भवति, भङ्गः न भवति। अनेकार्थानां पदानाम् उपयोगः। तत्र उच्चरद् भूरि कीलालः शुशुभे वाहिनी पतिः। तत्र कीलालः इत्युक्ते रक्तम्, वाहिनी इत्युक्ते नदी, वाहिनीपतिः इत्युक्ते सेना, क्षम्यतां, वाहिनी इत्युक्ते सेना, वाहिनीपतिः इत्युक्ते सेनापतिः। तदा युद्धे किं भवति? उच्चरद् भूरि कीलालः, सेनापतिः युद्धे सम्यक्तया युद्धं करोति, तदा अधिकः रक्तस्रावः भवति। किन्तु सः तद् रक्तस्रावं दृष्ट्वा तस्य भयः न जायते, तस्य शोभा वर्धते। युद्धे सेनापतिः अथवा सैनिकः, तस्य शोभा वर्धते एव। उच्चरद् उद्गच्छति, रक्तः उद्गच्छति, तदा सेनापतेः शोभा वर्धते। अन्यदर्थः एवम् अस्ति, कीलालः इत्युक्ते जलं, वाहिनी इत्युक्ते नदी, वाहिनीपतिः इत्युक्ते समुद्रः। तदा किं भवति? उच्चरद् भूरि कीलालः, तत्र तरङ्गरूपैः, तत्र एतत् नदी किं करोति? समुद्रं प्राप्नोति किल, तदा समुद्रस्य सौन्दर्यम् इतोपि वर्धते। कथं? तरङ्गरूपेण, तरङ्गैः समुद्रः शोभते। अवगतं वा? उच्चरद् इत्युक्ते उद्गच्छति। So by a river joining the ocean, it increases its beauty. तत्र तरङ्गैः, तत्र वाहिनी इत्युक्ते नदी एव, तत्र वाहिनीपतिः इत्युक्ते समुद्रः, एवं समुद्रः इति स्वीकरणीयम्। वाहिन्याः पतिः, वाहिनीपतिः, तत्र समुद्रस्य शोभा कदा वर्धते? तरङ्गैः। उच्चरद् तरङ्गैः, तत्र तरङ्गाः उद्गच्छन्ति चेत् तदा समुद्रस्य शोभा वर्धते। अवगतं वा? आम् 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 महोदय। अग्रे सभङ्गश्लेषः।
इदानीं इतः पूर्वं वयं यत्किमपि दृष्टवन्तः तद् अभङ्गश्लेषः एव आसीत्। इदानीं सभङ्गश्लेषः। कथम् अभङ्ग इत्युक्ते इदानीं एतत् अग्रिम उदाहरणेन तत्र सम्यक् अवगम्यते। अत्र किं भवति इत्युक्ते एकस्मिन्नेव पदे सन्धिविच्छेदः भवति। अन्यरीत्या सन्धिविच्छेदनं कुर्मः चेत् भिन्नार्थकानां भिन्नपदानां लाभः भवति। अत्र सर्वदो माधवः पायात् स यो गंगाम् अदीधरत्। अत्र माधवः इत्युक्ते सर्वे जानन्ति श्रीकृष्णः। श्रीकृष्णः सर्वदो माधवः पायात् रक्षतु। स यः गंगाम् अदीधरत् इत्यस्ति। श्रीकृष्णः कदा गंगाम् अदीधरत् इति प्रश्नः उदेति। गंगां कः अदीधरत्? गंगा कस्य मौले अस्ति? शङ्करस्य। तदा अत्र कथं श्रीकृष्णस्य कृते कथं वक्तुं शक्यते गंगाम् अदीधरत् इति? अतः तस्य सन्धिविच्छेदः करणीयः। अत्र कृष्णपक्षे पूर्वं वयं कृष्णपक्षे स्वीकुर्मः। सर्वदः सर्वं ददाति इति सर्वदः। सर्वदः माधवः कृष्णः पायात् रक्षतु। सः यः अगम् इत्युक्ते पर्वतः। अत्र किं भवति इत्युक्ते यो इत्यस्ति किल, तत्र यः अगम् इति कुर्मः चेत् तदा मध्ये अवग्रहः भवति किल। यो इति अत्र यो इति भूत्वा अवग्रहः आगच्छति। तथा योगं तत्र एतद् अपगच्छति, योगम् इति भवति। पूर्वरूपसन्धि। तदनन्तरं योगं गाम् इति अत्र गम् इति भवति, तदनन्तरं गाम् इति स्वीकर्तव्यम्। योगं गाम्। अवगतं वा? तत्र किं भवति अग्रे एकनिमिषम्। गामदीधरत् गोवर्धन पर्वतं। तदनन्तरं किं भवति इत्युक्ते गाम् इत्युक्ते भूमिः। भूमिः इति एकम् अर्थं स्वीकृत्य किं कुर्मः? यः पर्वतं भूमिम् इत्युक्ते वराहरूपे वराहावतारे भूमिम् उद्धृतवान्, कृष्णावतारे पर्वतम् उद्धृतवान्, अदीधरत् उद्धृतवान्। अवगतं वा? भगिनी सम्यक् न अवगतं, पुनः एकवारं वदतु शक्यते वा? वदामि। अत्र सर्वदः माधवः पायात्, तत्र क्लेशः नास्ति। सर्वदः सर्वं ददाति इति सर्वदः। माधवः कृष्णः पायात् रक्षतु। यः अगम् अगः
इत्युक्ते पर्वतः। यः अगं गाम् अदीधरत्, यः अगं पर्वतं भूमिम् अदीधरत् उद्धृतवान्। गाम् इत्युक्ते कौस् नास्ति तदपि अर्थः अस्ति। अत्र गोवर्धनपर्वतस्य गोशब्दस्यापि गाम् इति आगच्छति, किन्तु अत्र तस्य प्रसक्तिः नास्ति। अतः अत्र कस्य प्रसक्तिः अस्ति इत्युक्ते भूमेः प्रसक्तिः। अतः पर्वतं भूमिम् इति स्वीकुर्मः। यः अगं गाम्। अवगतं वा? कृष्णः सम्बोधनं चेत् अत्र गङ्ग वराहावतार, अत्र गम् गाम् इत्यस्ति। तत्र सन्धिः किं भवति? अत्र गम् अस्ति, अत्र गाम् अस्ति, तदा सन्धिः कथं भवति? परसवर्णः भवति। तदा किं भवति? गङ्गां गङ्गाम्। अवगतं वा? गङ्गाम्। गकारस्य स्थाने तत्र ङकारः आगच्छति किल? अवगतं वा? अनुस्वारस्य स्थाने क्षम्यताम् अनुस्वारस्य स्थाने गकारः आगच्छति। एवं गम् गाम्। अत्र गम् गाम् इत्यासीत्, अगं गाम् इति। तस्य किं भवति? गङ्गाम् इति भवति। अवगतम्? न अवगतं वा? अवगतम्। अत्र अगम् अगः इत्युक्ते पर्वतः। अगः इत्युक्ते पर्वतः। इदानीं किं भवति? तत्र पर्वतम् उद्धृतवान्, भूमिम् उद्धृतवान् इति अर्थद्वयं भवति। विषयद्वयं भवति, अर्थद्वयं इति न, विषयद्वयम्। अगं गाम्। अस्तु, अग्रे गच्छामः वा? इदानीं यः सर्वतः माधव अगं गां च अदीधरत् सः रक्षतु इति वाक्यस्य अर्थः। इदानीं शिवपक्षे तु सुलभः, किन्तु अत्र किं भवति? गङ्गाम् अदीधरत् शिवः, तत् सर्वे जानीमः, किन्तु सर्वतो माधवः तदा कथम् अर्थः जायते इत्युक्ते सर्वदा उमाधवः पायात्। उमापतिः गुणसन्धिः। कवयः कीदृशाः इति बहु आनन्दः जायते किल एतद् दृष्ट्वा। अत्र क्लेशः नास्ति, सर्वदा उमाधवः इति स्वीकुर्मः चेत् गङ्गाम् अदीधरत्। वो शिवस्य तत् इसमें उक्तं किल, सोमास्कन्दः स उमास्कन्दः सोमास्कन्दः तथा एव गङ्गां यः धरति सः पार्वतीपतिः रक्षतु। अग्रे एतत्तु अद्भुतमस्ति। अत्र किमित्युक्ते एकवारं शिवपार्वत्योः संवादः, एतदपि कश्चन कवेः
किं कल्पना इति वक्तुं शक्नुमः। तत्र कविः किं करोति इत्युक्ते शिवपार्वत्योः संवादं वदति। एकवारम् ईश्वरः बहिः गत्वा आगच्छति, द्वारं घट्टयति। तदा पार्वती पृच्छति, कस्त्वं, भवान् कः? तदा ईश्वरः वदति, अहं शूली। शूली इत्युक्ते त्रिशूलधारी। किन्तु तत्र अन्यदर्थः अर्थं स्वीकृत्य पार्वती वदति, मृगय भिषजम् इत्युक्ते भिषक् इत्युक्ते वैद्यः, भिषजं मृगय। शूली इत्युक्ते उदरवेदना अस्ति चेत् तत्र शूली इत्युक्ते उदरवेदना इत्यपि अर्थः। अतः सा वदति, एवं भवतः उदरवेदना अस्ति चेत् मृगय भिषजं, वैद्यस्य समीपं गच्छ। ईश्वरः वदति, नीलकण्ठः प्रिये अहम्। अहो प्रिये, अहं नीलकण्ठः। ईश्वरः वदति, अहं नीलकण्ठः। तदा पार्वती किं वदति? सा एषः मयूरः, मयूरस्यापि कण्ठः नीलः अस्ति, अतः सा वदति, केकां कुरु, ध्वनिं कुरु। तदा किं भवति? ईश्वरः वदति, अहं पशुपतिः। पशुपतिः इत्युक्ते तत्र पशूनां इति न, तत्र अज्ञानिनः सन्ति किल, अज्ञानिनां कृते तस्य तेषाम् अज्ञानस्य निवारणार्थं सः एव कार्यं करोति, तादृश पशुपतिः इति वदति। किन्तु पार्वती किं वदति? नैव दृष्टे विषाणे, विषाणः इत्युक्ते शृङ्गः। भवान् नन्दी अस्ति चेत्, नन्देः पतिः अस्ति चेत्, पशुपति वृषभस्य पतिः अस्ति चेत् वृषाणे न दृश्यते, न दृश्यतः। तदनन्तरम् ईश्वरः वदति, मुग्धे स्थाणुः, अहं स्थाणुः। स्थाणुः इत्युक्ते यः सर्वदा तिष्ठति, प्रलयकाले अपि तिष्ठति एव ईश्वरः, तादृशः स्थाणुः अहम्। तदा पार्वती वदति, न तरुर्वदति। तत्र सा कथं तस्य स्वीकरोति इत्युक्ते, स्थाणुः इत्युक्ते शाखारहितः वृक्षः। शाखा, पर्णानि, पुष्पाणि, फलानि किमपि न भवति, केवलम् एकं तरुः भवति, तत्र काष्ठः। तदा पार्वती वदति, तरुः न वदति, ट्री cannot speak इति। तदा ईश्वरः वदति, अरे अहं शिवायाः जीवितेशः, अहं पार्वत्याः प्राणनाथः, अहम् ईश्वरः। तदा शिवा इत्युक्ते शृगाली इत्यपि अर्थः। शृगाली इत्युक्ते फाक्स्। तदा पार्वती वदति, ओ शिवा वा, तदा अटव्यां गच्छतु। एवं ईदृशः हतवचाः वः चन्द्रचूडः पातु, सर्वान् रक्षतु
ईदृशः हतवचः पार्वत्याः उत्तरं दातुम् अशक्यः इदानीम् ईश्वरः तादृशः चन्द्रचूडः ईश्वरः अस्मान् पातु रक्षतु इति। The woman has the last word. तदेव क्वीन् अस्तु श्लोकः बहु सम्यक् अस्ति अस्तु अग्रे एतत् अन्यत् श्लोकमस्ति अत्र त्रातः काकोदरो येन द्रोग्धपि करुणात्मना पूतना मारणख्यातः स मे अस्तु शरणं प्रभुः। त्रातः काकोदरः येन द्रोग्धापि करुणात्मना पूतना मारणख्यातः स मे अस्तु शरणं प्रभुः। तत्र किं भवति इत्युक्ते येन करुणात्मना द्रोग्धापि काकोदरः त्रातः पूतना मारणख्यातः सः प्रभुः मे शरणम् अस्तु। तत्र येन करुणात्मना इत्युक्ते अत्र कृष्णपक्षे एव वयं स्वीकुर्मः। काकोदरः इत्युक्ते तस्य सर्पस्य विषये वदति। काकोदरः इत्युक्ते सर्पः किं करोति इत्युक्ते तत्र कालियः अत्र कालियस्य विषये अस्ति। तादृशः कालियः द्रोहकरी आसीत् तदापि श्रीकृष्णः तस्य हननं न करोति, तं रक्षति एव कालियं। तदनन्तरं पूतना मारणख्यातः पूतनायाः हननं कृत्वा ख्यातः सः श्रीकृष्णः मे रक्षतु। अन्यदेकं श्रीरामपक्षे अत्र काकः उदरे यस्य इति स्वीकरणीयं, यः सर्पान् खादति इति वदन्ति। तदनन्तरं कालियः बहु पीडाकारकः आसीत् तथापि तं रक्षितवान्, पूतनायाः हननं कृतवान् सः प्रभुः मम रक्षणां करोतु इति एकः अर्थः। इदानीं रामस्य विषये स्वीकुर्मः चेत् सुन्दरकाण्डे किम् अभवत्? तत्र काकासुरः इति एकः राक्षसः। सः कः आसीत्? जयन्तः इति इन्द्रस्य पुत्रः। सः काकस्य रूपेण, वायसः इत्युक्ते काकः, काकस्य रूपेण आगतः सीतां पीडितवान्। तदनन्तरं श्रीरामः दर्भं स्वीकृत्य तस्य अस्त्ररूपेण प्रयोगं कृत्वा सः तदा किमभवत्? तस्य नयनं तदा तस्मिन् समये काकः अदरः, दरः इत्युक्ते भीतिः, तत्र अदरः इत्युक्ते निर्भीतः, काकः अदरः निर्भीतः वायसः। तत्र निर्भीतः काकः द्रोहकारी आसीत् तदापि करुणात्मना, येन करुणात्मना त्रातः सः काक अदरः वायसः त्रातः। अत्र पूतनामारणख्यातः इत्यस्ति किल, तस्य पूतनामारणख्यातः
पूतनामा पूतनामा पूत इत्युक्ते किं पुण्यकरं पवित्रं पूतनामा पावन तस्य नाम एव अस्माकं सर्वान् कष्टान् हरति तादृश पुण्यनामा रणख्यातः श्रीरामः रणख्यातः अस्ति तादृश श्रीरामः मां रक्षतु नामा रणख्यात नामा दीर्घः अस्ति पूतनामा पूतनामा स्त्रीलिङ्गे अस्ति वा नाम पवित्रं नाम यस्य सः सम्यक् वा पवित्रं नाम यस्य सः अत्र काक अधरः काक उदरः कथं भवेत् तत्र काकः अधरः काकादरः काकादरः इति भवेत् किल अत्र एकनिमिषम् अत्र काकः काक उदर इत्यस्मिन् गुणसन्धिः काकोदरः इति अत्र किं भवति काकः अदरः इत्युक्ते तत्र विसर्गसन्धिः किल उत्व तथा गुणसन्धि विसर्गस्य न अदर अवग्रहः भवति न काकोदरः इति कथं भवेत् काकोदरः काकादरः भवेत् तदेव विसर्गस्य उत्वं भूत्वा उ योग गुणसन्धि ओ काकोदर Kako adarah becomes kakodarah with avagraha, right? That's purva rupa sandhi again. Avagraha chidna. Atara visarga sandhi. Visarga sandhim pashyantu. Astu. Agre etad griha. Can you go back, Mohade? Okay. Purva rupa sandhi nasti va? काकः अदरः काको पूर्वरूपसन्धिः अस्ति चेत् तत्र अवग्रहः भवति किल अत्र विसर्गस्य उत्वं भवति चेदपि अवग्रहः भवितुम् अर्हति किल काकोदर तदेव अवग्रह इस् ऑप्शनल अस्तु तद् अत्र गृहकार्यं एकनिमिषम् अहम् अन्यदपि अस्तु अत्र गृहकार्यस्य विषये किञ्चित् प्रश्नाः सन्ति वा नास्ति किल This was last week, Mahoday. I didn't do it yet. I'm behind on homework. Oh, एवं वा अस्तु तत्र प्रश्नाः सन्ति चेत् अनन्तरं वदन्तु अग्रे अन्यदेकं विषयं अद्य स्वीकुर्मः महोदय एका शङ्का अस्ति एकोना समासः अस्ति एकोना तस्य विग्रहः किम् एकेन नहीं समासस्य विग्रहः एकेन उना एकोना किन्तु उन इति शब्दं विशेषणम् अस्ति एकेन उना या एकया उना विग्रह एकेन ऊना एव ऊना इति स्त्रीलिङ्गं शब्दम् अस्ति वा ऊनः ऊना ऊना इति यदि ऊना इति स्त्रीलिङ्गं शब्दम् अस्ति तस्य विग्रह एकया ऊना भवति वा एकया ऊना न एकेन ऊना एकेन ऊना हि भवति सर्वदा
एकोना इत्येव प्रयोगम् अस्ति किल? एकेन ऊनम् एकेन ऊनः एकेन ऊना in all three त्रिलिङ्गेषु ऊना हि विग्रहः एकेन इति भवति वा? हा, इदानीं तत्र साहित्य एकनिमिषम् अत्र हा वयं दृष्टवन्तः दृश्यकाव्यं श्रव्यकाव्यम् इति। तत्र महाकाव्यं खण्डकाव्यं मुक्तकम् एतत् सर्वं पूर्वं दृष्टवन्तः किल? इदानीं शब्दालङ्कारः अर्थालङ्कारः एतदपि पठितम्। तदनन्तरं साहित्यदर्पणम् इति एकः ग्रन्थः अस्ति। तत्र परिच्छेदस्य संख्या अस्ति 6। तत्र महाकाव्यलक्षणम् इति दत्तमस्ति। यदि समयः लभ्यते चेत् तत्र गत्वा तत् पठन्तु। महाकाव्यस्य पठनात् पूर्वम् एतत् सर्वं ज्ञातव्यम्। इत्युक्ते तत्र कथं भवति महाकाव्यम् इत्युक्ते तस्य लक्षणानि कानि एतत् सर्वं ज्ञातव्यमस्ति। तत्र किं भवति महाकाव्ये इत्युक्ते सर्गबन्धः। महाकाव्यं तत्र बहुषु सर्गेषु अनुबन्धः भवति। तस्य एकः नायकः सुरः इत्युक्ते एकः देवः इत्युक्ते कश्चित् देवः। कुमारसम्भवे कस्य कृते काव्यमस्ति इत्युक्ते सुब्रह्मण्यस्य कृते कुमारस्वामी। तदनन्तरं महाकाव्ये यदि नायकः सुरः नास्ति चेत् तदा सद्वंशः क्षत्रियः, सद्वंशे जातः क्षत्रियः भवतु, धीरोदात्तगुणान्वितः भवतु। उदात्तगुणान्वितः क्षत्रियः सद्वंशीयः कथायाः नायकः भवतु इति। तदनन्तरं एकवंशभवा भूपाः कुलजा बहवोऽपि वा। तत्र यदि बहवः राजानः सन्ति एक एव वंशे, तदा तेषामपि महाकाव्ये तेषामपि नायकरूपेण स्वीकृत्य कर्तुं शक्यते। तदनन्तरं कुलजाः बहवोऽपि वा इत्युक्ते बहवः राजानः भवतु। तत्र रघुवंशकाव्ये दिलीपं स्वीकरोति कालिदासः। तदनन्तरं दिलीपः रघुः अजः दशरथः एवम् आगच्छति किल। तदनन्तरं शृङ्गारवीरशान्तानाम् एकः अङ्गीरसः इष्यते। तत्र कति रसाः सन्ति संस्कृतभाषायां? नवरसाः। के इति वक्तुं शक्यते वा? शृङ्गार हास्य करुण रौद्र वीर भयानक बीभत्स अद्भुत रौद्रे इति रसाः नवविधाः। शान्तः न आगतः किल तत्र? शृङ्गार हास्य करुण शान्तं शृङ्गार हास्य करुण रौद्र वीर भयानक बीभत्स अद्भुत शान्त इत्येति रसाः नवरसाः। नवरसाः। तेषु शृङ्गारः
भवतु, वीरः भवतु, शान्तरसः भवतु इति एकमेव प्रधानरसः। अङ्गीरसः इत्युक्ते प्रधानरसः। तत्र महाभारते सः आनन्दवर्धनः वदति, महाभारते कः रसः इति चिन्तयामः चेत् शान्तः एव प्रधानरसः। तत् कथम् इति वयं चिन्तयामः। किमर्थम् इत्युक्ते तत्र सर्वत्र वयं बीभत्स, भय, रौद्र एतत् सर्वं वीररसम् एतत् सर्वमेव अधिकतया तदेव पश्यामः। किन्तु सः वदति एतत् सर्वं कृत्वा अपि पाण्डवानां कृते शान्तिः कदा प्राप्यते? यस्मिन् समये ते तत्र वानप्रस्थ अज्ञातवासे अपि दुःखिताः एव आसन्। दुःखिताः आसन्, क्रोधः आसीत् भीमस्य। अतः ते सर्वं त्यक्त्वा गच्छन्ति किल अन्ते। तत्समये एव स्वर्गारोहणसमये तत्समये एव शान्तिम् अनुभवति। अतः कविः वेदव्यासः किं वक्तुम् इच्छति? शान्तः एव सर्वेषां जीवने प्रधानरसः भवतु इति वदति। किन्तु तत्र वाच्यरीत्या सः न वदति। अत्र शान्तिः शान्तरसः अस्ति, अत्र वीररसः अस्ति, अत्र शृङ्गाररसः अस्ति, एवं वाच्यरीत्या न वदति। तद् यः पठति सः सहृदयः, सः एव तस्य अनुभवं करोति। सर्वं कृत्वापि भयानक युद्धं कृत्वा अपि तेषां मनसि सन्तोषः न जायते, शृङ्गारः न जायते, वीरः न जायते, शान्तमेव। अतः शान्तरसः एव प्रधानः महाभारते इति आनन्दवर्धनः वदति। तदेव अत्र यदि अङ्गीरसः प्रधानरसः काव्ये, महाकाव्ये किं भवतु इत्युक्ते शृङ्गारः, वीरः, शान्तः। अङ्गानि सर्वे अपि रसाः सर्वे नाटकसन्धयः इत्युक्ते तत्र सर्वे रसाः तस्य अङ्गानि भवन्तु। तदनन्तरं नाटकसन्धिः भवतु, तत्र ब्रेक् इति वदामः किल तथा। इतिहासोद्भवं वृत्तम्। वृत्तम्, अत्र वृत्तम् इति शब्दस्य बहवः अर्थाः सन्ति। अत्र किम् इति स्वीकुर्मः चेत् तत्र आदौ इति। तदनन्तरम् इतिहासोद्भवं वृत्तम् अन्यद्वा सज्जनाश्रयम्। सज्जनानाम् एकनिमिषं ध्वनिः आगच्छति। सज्जनानाम् आधारीकृत्य एव, सज्जनान् आधारीकृत्य एव काव्यं भवतु। इतिहासात् भवतु, सज्जनान् आश्रित्य एव महाकाव्यं भवतु। तत्र चत्वारः तस्य वर्गाः। चत्वारः वर्गाः इत्युक्ते धर्मार्थकाममोक्षाः इति पुरुषार्थाः। तेषु एकं च फलं भवेत्। काव्यस्य आशयः किं भवेत् इत्युक्ते धर्मार्थकाममोक्षेषु एकः फलं फलरूपेण भवतु। तत्र आदौ नमस्क्रिया वस्तुनिर्देशः इति वदन्ति। इत्युक्ते तत् ये कवयः किं कुर्वन्ति, आदौ नमस्कारात्मक श्लोकान्
रचयन्ति। यथा कालिदासस्य शकुन्तलायां रघुवंशे कथं भवति? वागर्थाविव वागर्थाविव सम्पृक्तौ। तदेव। तदनन्तरं यदि नमस्क्रियात्मक श्लोकाः न सन्ति तदा आशीर्वादरूप श्लोकाः भवन्ति। तदा किं भवति इत्युक्ते, एकनिमिषम्, तदा किं भवति इत्युक्ते वह पातु इति तादृश इत्युक्ते सर्वान् रक्षतु इति भवति किल, सर्वेषां कृते आशीर्वादं प्राप्नोति कविः। तदनन्तरं वस्तुनिर्देशः, केचन कवयः किं कुर्वन्ति, वस्तु तत्र कथावस्तु किं भवति, किं भवेत्, अग्रे किं द्रष्टुं शक्यते पठितॄणां कृते इति वस्तुनिर्देशं कुर्वन्ति। तत्र एतत् तर्कशास्त्रस्य आदौ सः अन्नंभट्टः इति सः तस्य कृतिः अस्ति। तत्र किं वदति, निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसंग्रहः इति वदति। क्रियते तर्कसंग्रहः। तर्कसंग्रहं किमर्थं करोति इत्युक्ते बालानां सुखबोधाय। अत्र बालानाम् इत्युक्ते बालकाः इति न, ये तर्कशास्त्रस्य कृते बालाः। तत्र तेषां ज्ञानं नास्ति तर्कशास्त्रे, तादृशाः बालाः, तेषां कृते अहम् एतत् क्रियते, मया क्रियते तर्कसंग्रहः, तर्कम् इति वस्तुनिर्देशः करोति, वस्तुनिर्देशं करोति। एवं तदनन्तरं क्वचित् निन्दा खलादीनां, तत्र निन्दा भवति, खलादीनां निन्दा कुर्वन्ति। तदनन्तरं सतां च गुणकीर्तनम् इत्युक्ते इदानीन्तनकाले वयं पश्यामः, रावणः बहु उत्तमः आसीत्, कर्णः उत्तमः आसीत्, एतत् सर्वं, किन्तु महाकाव्ये एवं न भवति। सर्वदा उत्तमानाम् एव गुणकीर्तनं भवति, खलादीनां तु निन्दा भवत्येव। तदनन्तरम् एकवृत्तमयैः पद्यैः, अत्र वृत्तम् इत्युक्ते एतत् छन्दः, छन्दस्, तस्य विषये स्वीकर्तव्यम्। एकवृत्तमयैः पद्यैः अवसाने अन्यवृत्तकैः, तत्र एकस्य सर्गे एकमेव वृत्तं भवतु, तदनन्तरम् अन्तिमश्लोकद्वयं प्रायः अन्यस्मिन् छन्दसि भवतु इत्यर्थः। नातिस्वल्पा नातिदीर्घाः सर्गाः अष्टाधिकाः इह। अत्र महाकाव्ये अष्टसर्गाः भवन्त्येव, तस्य उपरि अपि भवितुं शक्यते, किन्तु न्यूनः न भवेत्। तदनन्तरम् अत्यल्प तत्र अतिदीर्घः अपि न भवेत्, अत्यल्पः न भवेत् इति मॉडरेशन इति वदामः किल, तथा नानावृत्तमयः क्वापि सर्गः कश्चन दृश्यते।
कदाचन कदाचित् तत्र एकमेव छन्दः इति न बहवः अपि तत्र सर्गे भवन्ति। सर्गान्ते भावि सर्गस्य कथायाः सूचना भवति। तत्र सर्गस्य अन्ते अग्रिमसर्गस्य कथा किं भवति इति तस्य सूचना ददाति। तदनन्तरं संध्या, सूर्य, इंदु, रजनी, प्रदोष, ध्वान्त इत्युक्ते अंधकारः, वासराः, प्रातः, मध्याह्न, मृगया, रात्रि, वनसागराः, तेषां शृङ्गारस्य, मुनिः, स्वर्गस्य, रणप्रयाणः, तत्र एतत् शिशुपालवधं स्वीकुर्मः चेत् तत्र रणप्रयाणः, श्रीकृष्णः यादवानां सह तत्र एतस्य राजसूययागं तत्र युधिष्ठिरः राजसूययागं करोति किल, तत्समये श्रीकृष्णः सर्वान् यादवान् स्वीकृत्य तत्र गच्छति। तत्र रणप्रयाणः, तत्र अन्ते सः शिशुपालस्य वधा भवति, अतः रणप्रयाणः, तत्र प्रयाणः कथं भवति तेषां, कुत्र कुत्र कस्मिन् मार्गे गच्छन्ति, किं किं पश्यन्ति मार्गे, तत्सर्वं विवृतमस्ति तत्र। तदनन्तरं यज्ञमन्त्रपुत्रादयः, पुत्रजन्मं तत्सर्वं वर्णनीया यथा योगं साङ्गोपाङ्गामि इह। तदनन्तरं कवेर्वृत्तस्य वा नाम्ना नायकस्य अन्यतरस्य वा नाम अस्य सर्गोपादेय कथाया सर्गनाम। तत्र सर्गस्य नाम अपि यदा कदापि उक्तं भवति। एवं तदनन्तरं पञ्चमहाकाव्यानि कानि इत्युक्ते कालिदासस्य रघुवंशं, कालिदासस्य एव कुमारसम्भवं, भारवेः किरातार्जुनीयं, माघस्य शिशुपालवधं, श्रीहर्षस्य नैषधीयचरितम्। तत्र रघुवंशमहाकाव्ये 19 सर्गाः उपलब्धाः। तत्र सम्पूर्ण काव्यम् उपलब्धम् इति वक्तुं न शक्यते। 19 सर्गाः एव उपलब्धाः। तदनन्तरं नायकाः रघुकुलोत्पन्नाः धीरोदात्ताः राजानः। प्रधानरसः कः इत्युक्ते वीररसः। वृत्तम् इतिहासोद्भवम्, तत्र रामायणात् स्वीकृतम्। आदौ नमस्कारात्मकं मङ्गलं कृतमस्ति। तत्र प्रथमसर्गे अनुष्टुप्, अन्तिमश्लोके प्रहर्षिणी, द्वितीयसर्गे उपजातिः, अन्तिमश्लोके मालिनी इति छन्दस्। प्रत्येकं सर्गस्य अन्ते अग्रिमसर्गस्य कथा सूचना भवति। यथोचितं वर्णानि, काव्यस्य नाम नायकानाम् आधारेण। सर्गाणां नामानि नन्दिनी वरप्रदानं, रघुदिग्विजयः, इन्दुमती स्वयंवरः, एतादृशं भवति। तदनन्तरं कालिदासः कविकुलगुरुः इति प्रख्यातः। तत्र कालिदासस्य कृतयः इत्युक्ते रघुवंशं, कुमारसम्भवम् इति महाकाव्यं, ऋतुसंहारः, मेघदूतम् इति खण्डकाव्यं, नाटकानि मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलम् इति। अवगतं वा? एतत् सर्वं पीठिका अभवत्। अग्रे वयं रघुवंशं पठामः। अलङ्काराणाम् अपि
यत् किमपि तत्र कोविदपरीक्षायाः कृते यत् किमपि पठनीयं तत् सर्वं पठितम् अलङ्काराः। तत्र छन्दस् इत्युक्ते तद् यथा वयं रघुवंशस्य पठनं कुर्मः तत् समये एव किञ्चित् समयं छन्दसः कृते दत्वा पठामः। अवगतं वा? अस्तु, समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय।